अपवा एतस्माच्छ्रीराष्ट्रम् क्रामति योऽश्वमेधेन यजते ब्राह्मणो वीणा गाथिनो गायतः श्रिया वा एतद्रूपम् यद्वीणा श्रियमेवास्मिम् तद्धत्तः यदा खलु वै पुरुषः श्रियमश्नुते वीणास्मै वाद्यते तदाहुः यदुभौ ब्राह्मणो गायेताम् प्रभृगम् सुखास्माच्छ्रीः स्यात् न वै ब्राह्मणे श्रीरमत इति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगम् राजन्यः तथाहास्य ब्रह्मणा च क्षत्रेण चोभयतः श्रीः परिगृहीता भवति तदाहुः यदुभौ दिवा गायेताम् अपास्माद्राष्ट्रम् क्रामेत् न वै ब्राह्मणे राष्ट्रगम् रमत इति यदा खलु वै राजा कामयते अथ ब्राह्मणम् जिनाति दिवा ब्राह्मणो गायेत् नक्तगुम् राजन्यः ब्रह्मणो वै रूपमहः क्षत्रस्य रात्रिः तथाहास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रम् परिगृहीतम् भवति इत्यददा इत्ययजथा इत्यपच इति ब्राह्मणो गायेत् इष्टापोर्तम् वै ब्राह्मणस्य इष्टापोर्तेनैवै नगुम् स समर्थयति इत्यजिना इत्ययुध्यथा इत्यमुगुम् सङ्ग्राममहन्निति राजन्यः युद्धम् वै राजन्यस्य युद्धेनैवै नगुम् स समर्थयति अक्लप्ता वा एतस्यर्तव इत्याहुः योऽश्वमेधेन यजत इति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट्सम्पद्यन्ते षड्वा ऋतवः ऋतो नैवास्मै कल्पयतः ताभ्यागुम् सद्यस्थायाम् अनोयुक्ते च शते च ददाति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वेषु वा येषु लोकेषु मृत्यवोन्वायत्ताः तेभ्यो यदाहुतेर्न जुहुयात् लोके लोकयेनम् मृत्युर्विन्देत् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यभिपूर्वमाहुतेर्जुहोति लोकाल्लोकादेव मृत्युमवयजते नैनल्लोके लोके मृत्युर्विन्दति यदमुष्मै स्वाहामुष्मै स्वाहेति जुह्वत्सञ्चक्षीता बहुम् मृत्युममित्रम् कुर्वीत मृत्यवे स्वाहेत्येकस्मा एवैकाञ्जुहुयात् एको वा अमुष्मिल्लोके मृत्योः अशनया मृत्युरेव तमेवामुष्मिल्लोके वयजते भ्रूणहत्या हे स्वाहेत्यवभृथ आहुतिम् जुहोति भ्रूणहत्यामेवावयजते तदाहुः यद्भ्रूणहत्या पात्र्यथ
तस्माद्यज्ञेऽपि क्रियत इति अमृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वाव मृत्युरिति यद्भ्रूणहत्याये स्वाहेत्यवभृथ आहुतिम् जुहोति मृत्युमेवाहुत्या तर्पयित्वा परिपाणम् कृत्वा भ्रूणघ्ने भेषजम् करोति एतागम् हवैमुण्डिभ औदन्यवः भ्रूणहत्यायै प्रायश्चित्तिम् विदाञ्चकार यो हास्यापि प्रजायाम् ब्राह्मणगम् हन्ति सर्वस्मै तस्मै भेषजम् करोति जुम्भकाय स्वाहेत्यवभृथ उत्तमामाहुतिम् जुहोति वरुणो वै जुम्भकः अन्तत एव वरुणमवयजते खनतेर्विक्लिधस्य शुक्लस्य पिङ्गाक्षस्य मूर्धम् जुहोति एतद्वै वरुणस्य रूपम् रूपेणैव वरुणमवयजते वरुणो वा अश्वः तम् देवतया व्यर्थयति यत्प्राजापत्यम् करोति नमो राज्ञे नमो वरुणायेत्याह वरुणो वा अश्वः स्वयैवैनम् देवतया समर्थयति नमोऽस्माय नमः प्रजापतय इत्याह प्राजापत्यो वा अश्वः स्वयैवैनम् देवतया समर्थयति नमोऽधिपतय इत्याह धर्मो वा अधिपतिः धर्ममेवावरुन्धे अधिपतिरस्यधिपतिम् मा कुर्वधिपतिरहम् प्रजानाम् भूयासमित्याह अधिपतिमेवैनगुम् समानानाम् करोति माम् धेहि मयि धेहीत्याह आशिषमेवैतामाशास्ते उपाकृताय स्वाहेत्युपाकृते जुहोति आलब्धाय स्वाहेति नियुक्ते जुहोति हुताय स्वाहेति हुते जुहोति तेषाम् लोकानामभिजित्यै प्रवा एष येभ्यो लोकेभ्यश्च्यवते स्वमेधेन यजते आग्नेयमैन्द्राग्नमाश्विनम् तान् पशो नालभते प्रतिष्ठित्यै यदाग्नेयो भवति अग्निः सर्वा देवताः देवता एवावरुन्धे ब्रह्म वा अग्निः क्षत्रमिन्द्रः यदैन्द्राग्नो भवति ब्रह्मक्षत्रे एवावरुन्धे यदाश्विनो भवति आशिषामवरुध्यै त्रयो भवन्ति त्रय इमे लोकाः येष्वेव लोकेषु प्रतितिष्ठति अग्नये गुम्भोमुचेष्टा कपाल इति दशहरिषमिष्टिम् निर्वपति दशाक्षरा विराट् अन्नम् विराट् विराजैवान्नाद्यमवरुन्धे अग्नेर्मन्वे प्रथमस्य प्रचेतस इति याज्यानुवाक्या भवन्ति सर्वत्वाया ओ